पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्शतशो नृप मध्ये भुवि समासीनाः चतुष्षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिक्या माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वत् अरुणी पुनरारुणी प्रकृतिर्विकृतिर्सृष्टिः स्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्धिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यान्या सुरासुरविमर्दिनी लम्बोष्ठी चोर्ध्वकेशी च बहुशीर्षा वृकोदरी रथरेखाह्वया पश्चात् शशिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमथना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चात् विश्वरूपासुरादिका क्षयङ्करी भवेश्चक्तिः अक्षोभ्या च ततः परम् सत्यवादिन्यथ प्रोक्ता बहुरूपा शुचिव्रता उदराख्या च वागीशी चतुष्षष्टिमिता स्मृताः ज्वलज्जिह्वाननः सर्वा वमन्तो वह्निमुल्बणं जलं पिबामः सकलं संहरामो विभावसुं पवनं स्तम्भयामोऽद्या भक्षयामोऽखिलं जगत् इति वाचं सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वा युद्धायैवोत्सुकाः सदा दंष्ट्राकटकटारावैः बधिरीकृतदिङ्मुखा पिङ्गोर्ध्वकेश्यः सम्प्रोक्ताः चापबाणकराः सदा शताक्षौहिणिका सेनापि एकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्ष्यब्रह्माण्डनाशने शतौक्षौहिणिका सेना तादृशी नृपसत्तमा किं न कुर्वा जगत्यस्मिन् अशक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् स्थाले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वत् गणानां गणना तथा।